ओं नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं पंचमस्कन्धः अथ प्रथमोऽध्यायः। राजोवाच प्रियव्रतो भागवत आत्मा रामः कथं मुने गृहे रमतयन्मूलः कर्मबन्धः पराभवः। राजोवाच प्रियव्रतो भागवत आत्मा रामः कथं मुने गृहे रमतयन्मूलः कर्मबन्धः पराभवः। नूनं मुक्तसङ्गानां तादृशानां द्विजर्षभ गृहेष्वभिनिवेशोऽयं पुंसां भवितुमर्हति। महतां खलु विप्रऋषे उत्तमश्लोकपादयोः छाया निर्वृतचित्तानां न कुटुम्बे स्पृहामतिः। संशयोऽयं महान् ब्रह्मण्ये दारागारसुतादिषु सक्तस्य यत्सिद्धिरभूत् कृष्णे च मतिरच्युता। श्रीशुक उवाच बाढमुक्तं भगवत उत्तमश्लोकस्य श्रीमच्चरणारविन्दमकरन्दरस आवेशितचेतसो भागवत परमहंसदयितकथां किञ्चिदन्तराय विहतां स्वां शिवतमां पदवीं न प्रायेण हिन्वन्ति। यर्हि वा वह राजन् स राजपुत्रः प्रियव्रतः परमभागवतो नारदस्य चरणोपसेवयाञ्जसावगत परमार्थसतत्वो ब्रह्मसत्रेण दीक्षिष्यमाणो अवनितरपरिपालनाय आम्नातप्रवरगुणगणैकान्तभाजनतया स्वपित्रोपामन्त्रितो भगवति वासुदेव एव अव्यवधानसमाधियोगेन समावेशितसकलकारकक्रियाकलापो नैवाभ्यनन्दते। यद्यपि तदप्रत्याम्नातव्यं तदधिकरण आत्मनोऽन्यस्मात् असतोऽपि पराभवमन्वीक्षमाणः। अथः भगवानादिदेव एतस्य गुणविसर्गस्य परिबृंहणानुध्यानव्यवसितसकलजगदभिप्राय आत्मयोनिः अखिलनिगमनिजगणपरिवेष्टितः स्वभवनात् अवततार। स तत्र तत्र गगनतर उडुपतिरिव विमानावलिभिः अनुपथममरपरिवृढैः अभिपूज्यमानः पथि पथि च वरूथशः सिद्धगन्धर्वसाध्यचारणमुनिगणैः उपगीयमानो गन्धमादनद्रोणीम् अवभासयन्नुपससर्प। तत्र ह वा एनं देवर्षिर्हंसयानेन पितरं भगवन्तं हिरण्यगर्भमुपलभमानः सहसैवोत्थायार्हणेन सह पिता पुत्राभ्याम् अवहिताञ्जलिरुपतस्थे। भगवानपि भारत तदुपनीतार्हणः सूक्तवाकेन अतितरां मुदितगुणगणावतारसुजयः प्रियव्रतमादिपुरुषस्तं सदयः सावलोक इति होवाच। श्रीभगवानुवाच निबोधतातेदमृतं ब्रवीमि मासूयितुं देवमर्हस्य प्रमेयं भयं भवस्ते तत एष महर्षिः वहाम सर्वे विवशायस्य दिष्टं न तस्य कश्चित्तपसा विद्यया वा न योगवीर्येण मनीषया वा नैवार्थधर्मैः परतस्वतो वा कृतं विहन्तुं तनुभृद्विभूयात्। भवाय नाशाय च कर्म कर्तुं शोकाय मोहाय सदा भयाय सुखाय दुःखाय च देहयोगम् अव्यक्तदिष्टं जनताङ्गधत्ते यद्वाचितन्त्यां गुणकर्मदामभिः सुदुस्तरैर्वत्स वयं सुयोजिताः सर्वे वहामो बलिमीश्वराय प्रोतानसीवद्विपदे चतुष्पदः ईशाभिसृष्टं ह्यवरुन्ध्महेङ्ग दुःखं सुखं वा गुणकर्मसङ्गाते आस्थाय तत्तद्यजयुङ्क्तनाथः चक्षुष्मतान्धा इव नीयमाणाः मुक्तोऽपि तावद्बिभृयात् स्वदेहम् आरब्धमश्नन्नभिमानशून्यः यथानुभूतं प्रतियातनिद्रः किन्त्वन्यदेहाय गुणान्न वृङ्क्ते भयं प्रमत्तस्य वनेष्वपि स्यात् यतः स आस्ते सहषत्सपत्नः
जितेन्द्रियस्यात्मरतेर्बुधस्य गृहाश्रमः किन्नु करोत्यवद्यं यक्षत्सपत्नान् विजिगीषमाणो गृहेषु निर्विश्य यतेत पूर्वम् अत्येति दुर्गाश्रित ऊर्जितारीणे क्षीणेषु कामं विचरेद्विपश्चित् त्वं त्वब्जनाभाङ्घ्रिसरोजकोश दुर्गाश्रितो निर्जितषट्सपत्नः भुङ्क्ष्वेह भोगान् पुरुषातिदिष्टाने विमुक्तसङ्गः प्रकृतिं भजस्व। श्रीशुक उवाच इति समभिहितो महाभागवतो भगवतस्त्रिभुवनगुरोः अनुशासनम् आत्मनो लघुतया वनतशिरोधरो बाढमिति स बहुमानमुवाह। भगवानपि मनुना यथावत् उपकल्पिता भजितिः प्रियव्रतनारदयोः अविषममभिसमीक्षमाणयोः आत्मसमवस्थानम् अवाङ्मनसं क्षयम् अव्यवहृतं प्रवर्तयन्नगमत्। मनुरपि परेणैवं प्रतिसन्धितमनोरथः सुरर्षिवरानुमतेन आत्मजम् अखिलधरामण्डलस्थितिगुप्तया आस्थाप्य स्वयम् अतिविषमविषयविषजलाशयाशाया उपरराम। इति ह वावस जगतीपतिः ईश्वरेच्छयाधिनिवेशितकर्माधिकारो अखिलजगद्वन्धध्वंसनपरानुभावस्य भगवत आदिपुरुषस्य अङ्घ्रियुगल अनवरतध्यानानुभावेन परिरन्धितकषायाशयो अवदातोऽपि मानवर्धनो महतां महीतलमनुशशास। अथ च दुहितरं प्रजापतेर्विश्वकर्मण उपयेमे बर्हिष्मतीं नाम तस्यामुहवाव आत्मजान आत्मसमानशीलगुणकर्मरूपवीर्योदारान् दशभावयां बभूव कन्यां च यवीयसीम् ऊर्जस्वतीं नाम आग्नेध्रेध्मजिह्वयज्ञबाहुमहावीरहिरण्यरेतो घृतपृष्ठसवनमेधातिथि वीतिहोत्र कवय इति सर्व एवाग्निनामानः। एतेषां कविर्महावीरः सवन इति त्रय आसन्नूर्ध्वरेतसः त आत्मविद्यायामर्भभावादारभ्य कृतपरिचयाः पारमहंस्यमेवाश्रममभजन्। तस्मिन्नु हवा उपशमशीलाः परमर्षयः सकलजीवनिकायावासस्य भगवतो वासुदेवस्य भीतानां शरणभूतस्य श्रीमच्चरणारविन्दाविरतस्मरणाविगलित परमभक्तियोगानुभावेन परिभावितान्तर्हृदयाधिगते भगवति सर्वेषां भूतानामात्मभूते प्रत्यगात्मन्येवात्मनः तादात्म्यमविशेषेण समीयुः। अन्यस्यामपि जायायां त्रयः पुत्रा आसन् उत्तमस्तामसो रैवत इति मन्वन्तराधिपतयः। एवमुपशमायनेषु स्वतनयेषु अथ जगतीपतिः जगतीमर्बुदान्येकादश परिवत्सराणाम् अव्याहताखिलपुरुषकारसारसम्भृतदोर्दण्ड युगलापीडितमौर्वीगुणस्तनितविरमितधर्मप्रतिपक्षो बर्हिष्मत्याश्चानुदिनमेधमानप्रमोदप्रसरणयौषिण्यव्रीडाप्रमुषित हासावलोकरुचिरक्ष्वेल्यादिभिः पराभूयमानविवेक इव अनवबुध्यमान इव महामना बुभुजे। यावदवभासयति सुरगिरिमनुपरिक्रामन् भगवानादित्यो वसुधातलमर्धेनैव प्रतपति अर्धेनावच्छादयति तदा हि भगवदुपासनोपजितातिपुरुषप्रभावः तदनभिनन्दन् समजवेन रथेन ज्योतिर्मयेन रजनीमपि दिनं करिष्यामीति सप्तकृत्वस्तरणिमनुपर्यक्रामत् द्वितीय इव पतङ्गः। ये वा ऊह तद्रथचरणेमि कृतपरिखाताः ते सप्तसिन्धव आसन् यत एव कृताः सप्तभुवो द्वीपाः जम्बूप्लक्षशाल्मलिकुशक्रौञ्च शाकपुष्करसंज्ञास्तेषां परिमाणं पूर्वस्मादुत्तरवुत्तरो यथासङ्ख्यं द्विगुणमानेन बहिः समन्तत उपक्लृप्ताः।
क्षारोदे क्षुरसोद सुरोद घृतोद क्षीरोद दधिमण्डोद शुद्धोदाः सप्तजलधयः सप्तद्वीपपरिखा इवाभ्यन्तरद्वीपसमाना एकैकस्येन यथानुपूर्वं सप्तस्वपि बहिर्द्वीपेषु पृथक् परित उपकल्पितास्तेषु जम्बुवादिषु बर्हिष्मतीपतिः अणुव्रतानात्पजानाग्निध्रेध्मजिह्वयज्ञबाहु हिरण्यरेतो घृतपृष्ठ मेधादिथिवीतिहोत्रसंज्ञाने यथासङ्ख्येन एकैकस्मिन् एकमेवाधिपतिं विदधे दुहितरं चोर्जस्वतीं नामोशनसे प्रायच्छते यस्यामासीत् देवयानी नाम काव्यसुता नैवं विधः पुरुषकार उरुक्रमस्य पुंसां तदङ्घ्रिरजसाजितषड्गुणानां चित्रं विदूरविगतः सकृदाददीत यन्नामधेयमधुना स जहाति बन्धम् स एवमपरिमितबलपराक्रम एकदा तु देवर्षिचरणानुशयनानुपतित गुणविसर्गसंसर्गेणानिर्वृतमिवात्मानं मन्यमान आत्मनिर्वेद इदमाह अहो असाध्वनुष्ठितं यदभिनिवेशितो अहमिन्द्रियैः अविद्यारचितविषमविषयान्धकूपे तदलमलममुष्या वनिताया विनोदमृगं मां धिग्धिगिति गर्हयाञ्चकार परदेवताप्रसादाधिगतात्मप्रत्यवमर्शेन अनुप्रवृत्तेभ्यः पुत्रेभ्य इमां यथादायं विभज्य भुक्तभोगां च महिटे मृतकमिव सह महाविभूतिमपहाय स्वयं निहितनिर्वेदो हृदि गृहीतहरिविहारानुभावो भगवतो नारदस्य पदवीं पुनरेवानुससार तस्य वा एते श्लोकाः प्रियव्रतकृतं कर्म को नु कुर्याद्विनेश्वरं यो नेमिनिम्नैरकरोत् छायां घ्नन् सप्तवारिधीने भूसंस्थानं कृतं येन सरिद्गिरिवनादिभिः सीमा च भूतनिर्वृत्यै द्वीपे द्वीपे विभागशः भौमं दिव्यं मानुषं च महित्वं कर्मयोगजं यश्चक्रे निरयौपम्यं पुरुषानुजनप्रियः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे प्रथमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।